श्रीसद्दानलक में ध्यान शोकाः जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषान् करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषां करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषां करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषां करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषां करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्कषां करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये। जटामुकुटसंयुतां स्थिरासनसमन्विताम्
अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेविता पार्श्वयोर्द्वयोः बालसेनानि सङ्काशाः करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेविता पार्श्वयोर्द्वयोः बालसेनानि सङ्काशाः करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटामुकुटसंयुक्ता स्थिरासनसमन्विता अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेविता पार्श्वयोर्द्वयोः बालसेनानि सङ्काशाः करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेविता पार्श्वयोर्द्वयोः बालसेनानि सङ्काशाः करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये जटामुकुटसंयुतां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवेतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेविता पार्श्वयोर्द्वयोः बालसेनानि सङ्काशाः करुणापूरिताननाम महाराज्ञीं च सन्तानलक्ष्मीमिष्टार्थसिद्धये